शांति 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 नीलांबरधरं देवं नीलवर्णं शनैश्चरम् छायापुत्रं महावीरं सर्वदुःखहरं भजे। अथ ध्यानम् एकाग्रचित्तः साधकः शुद्धहृदये समासीनः प्राणान् संयम्य शनैश्चरस्य ध्यानं कुर्यात्। नीलाकाशसम्प्रभं देवं मन्दगतिं करुणानिधिं दृष्ट्या गम्भीरं मौनमूर्ति धर्मयाय प्रकाशकम् मस्तके मुकुटं दिव्यं नेत्रयोः सत्यतेजसम् करयोदण्डं शूलं च न्यायस्य प्रतिरूपकम् छायासुतं लोकगुरुं कर्मफलप्रदायकम् न क्रोधेन न लोभेन न भयेन न पक्षपातकता केवलं कर्म साक्षि सन् सर्वेषां पथिदर्शकः यः शनैश्चरं ध्यायति नित्यं श्रद्धा समन्वितः तस्य क्लेशः